ராதே கிருஷ்ணா. ஓம் ஸ்ரீ மகாபெரிவா சரணம். நமஸ்காரம். நாராயணியமில் இப்போ 54வது தசகத்திலேருந்து படிக்கலான் இருக்கேன். ஓம் ஸ்ரீ ஹரையே நமஹ. त्वत्सेवोत्कल सौभरिनामपूर्वं कालिन्द्यन्दद्वादशाब्दं तपस्यन् मीनौ राते स्नेहवान् भोगलोले ताक्ष्यं साक्षात् ऐषताग्रो कदाचित् त्वद्वाहं तं सक्षुधं तृक्षसूनु मीनं कञ्चित् जक्षतं लक्षयन् सः तप्तचित्ते शब्दवानत्र चेत्त्वं जन्तून् भोक्ता जीवितं चापि मोक्ता तस्मिन् काले कालयक्ष्वेलदर्पात् सर्पाराथे कल्पितं भागमश्नन् तेन क्रोधात् त्वत्पदाम्भोजभाजा तद्धुरापं घोरे तस्मिन् सूरजानिरवासे तीरे वृक्षाः वीक्षताक्ष्वेलवेगात् पक्षियुराथापेतुरभ्रे पतन्तः कारुण्याद्रं त्वन्मनस्तेन जातम् काले तस्मिन्नेकदासीरपाणिं मुक्त्वा याते यामुनं काननान्तं त्वय्युद्धाम ग्रीष्मभीष्मोष्मतप्ताः गोपालाः व्यापिबन्क्ष्वेलतोयं नश्य जीवान् विच्युताङ्क्ष्मातले तान् विश्वान् पश्यन् अच्युतत्वं दयार्द्रः प्राप्योपान्तं जीवयामासि तद्राक् पीयूषाम्भोवर्षिभिः श्रीकटाक्षैः किं किं जातो हर्षवर्षातिरेकः सर्वाङ्गेष्वित्युत्थिता गोपसङ्घाः दृष्ट्वाग्रे त्वां त्वत्कृतं तद्विदनतः त्वामालिङ्गन् दृष्टनानाप्रभावाः गावच्चैवं लब्धजीवाक्षणेन स्फीतानन्दाः त्वां च दृष्ट्वा पुरस्तात् द्रागाववृः सर्वतो हर्षबाष्पं व्यामुञ्चन्त्यो मन्दमुद्यन्निनादाः रोमाञ्चोऽयं सर्वतो नश्शरीरे भूयः सन्तः काचिदानन्दमूर्च्छाम् आश्चर्योऽयं श्वेलवेगो मुकुन्देति उक्तो गोपैः नन्दितो वन्दितो भूः एवं भक्तान् मुक्तजीवानपि त्वं मुग्धापाङ्गैः अस्तरोगां स्तनोषि तादृग्भूतस्फीतकारुण्यभूमा रोगात्पायाः वायुगेहाधिनाथम्. ஓம் ஸ்ரீ ஹரையே நமஹ. தசகம் 55. अथवारिणि घोरतरं फणिनं प्रतिवारयितुं कृतधीर्भगवन् धृतमारिततीरगणीपतरुं विषमारुतशोषितपर्णचयम् अधिरुह्य पदाम्बुरुहेण च तं नवपल्लवतुल्यमनोजरुचां ह्रदवारिणि दूरतरण्यपतः परिघूर्णितघोरतरङ्गगणे भुवनत्रयभारभृतो भवतो गुरुभारविकम्पि विजृम्भिजलां परिमज्जयति स्मद्धनुशतकं तटिनी झटिति स्फुटघोषवती अथ दिक्षु विदिक्षु परिक्षुभित भ्रमितोदर वारिनिनादभरैः उदकादुदगादुरगाधिपतिः त्वदुपान्तमशान्तरुषान्धमनाः
फणशृङ्गसहस्रविनिसृमर ज्वलदग्निकनोग्रविशाम्बुधरं पुरतः पणिनं समलोकयथा बहुशृङ्गिनमञ्जनशैलमिव ज्वलदक्षिपरिक्षरदुग्रविश श्वशनोष्मभरः स महाभुजगः परिदर्श्य भवन्तमनन्दबलं परिवेष्ट्य यदस्फुटचेष्टमहो आविलोक्य भवन्तमताकुलिते तटकामिनि बालकधेनुगणे व्रजगेहतलेप्यनिमित्तशतं समुदीक्ष्य गता यमुनां पशुपाः अखिलेषु विभो भवदीयदशाम् अवलोक्य जिहासुषु जीवभरम् फणिबन्धनमाशु विमुच्य जवात् उदगं यतः सजुषा भवताम् अधिरुह्य ततः फणिराजफणान् ननु ते भवता मृदुपादरुचाम् कलशिञ्जितनूपुरमञ्जुमिलत्करकङ्कण सङ्कुलसङ्क्वणितम् जघृषुः पशुपास्तुतुषुर्मुनयो ववृषुः कुसुमानि सुरेन्द्रगणाः त्वयि नुत्यति मारुदगेहपते परिपाहि स मां त्वमदान्दगदात्। ओम श्री हरये नमः। दशकं 56 रुचिरकम्पितकुण्डलमण्डलः सुचिरमीशननर्तितपन्नगे अमरताडितदुन्दुभिसुन्दरं वियति गायति दैवतयौवते नमति यद्यदमुष्य शिरोहरे परिविहाय तदुन्नतमुन्नतं परिमतन् पदपङ्करुहाचिरं व्यहरथा करतालमनोहरम् त्वदवभग्नविभुग्नफणागणे कलितशोणितशोणितपातसिः पणिपताववसीदति सन्नताः तदबलास्तव माधवपादयोः अयि पुरैव चिराय परिश्रुत त्वदनुभावविलीनहृदोहिताः मुनिभिरप्यवनवाप्यपतैस्तवैः नुनुवुरीश भवन्तमयन्त्रितं फणिवधूगणभक्तिविलोकन प्रविकसत्करुणाकुलचेतसा फणिपतिर्भवताच्युतजीवितः त्वयि समापितमूर्तिरवानमत् रमणकं व्रजवारिधिमध्यगं फणिरिपुर्न करोति विरोधिताम् इति भवद्वचनान्यतिमानयन् फणिपतिर्निरगादुरकैः समम् फणिवधूजनदत्तमणिव्रज ज्वलितहारदुकूलविभूषितः तटगतैः प्रमदाशुविमिश्रितैः समगथा स्वजनैर्दिवसावधौ निशिपुनस्तमसा व्रजमन्दिरं व्रजितुमक्षमयेव जनोत्करे स्वपति तत्र भवच्चरणाश्रये दवकृशानुररुन्धसमन्ततः प्रबुधितानत पालय पालयेति उदयदातरवान् पशुपालकान् अवितुमाशुपपातमहानलं किमिह चित्रमयं खलु ते मुखं शिखिनिवर्णत एव हि पीतता परिलसत्यधुना क्रिययाप्यसौ इति नुतः पशुपैर्मुदितैर्विभो हर हरे दुरितैः सह मे गदान्। ओम श्री हरये नमः। दशकं 57 रामसख क्वापि दिने कामद
भगवन् गतो भवान् विपिनौ सुनुभिरपि गोपानां धेनुभिरपि संवृतो लसद्वेषः सन्दर्शयन् बलाय स्वैरं बृन्दावनश्रियं विमलां काण्डीरैः सह बालैः भाण्डीरकमागमो वटं क्रीडन् तावत्तावकनिधनस्पृहयालुर्गोपमूर्तिर्दयालुः दैत्यप्रलम्बनामा प्रलम्बबाहुं भवन्तमापेदे जानन्नप्यविजानन्निव तेन समौ निबद्धसौहार्दः वटनिकटे पटुपशुपव्याबद्धौ द्वन्द्वयुद्धमारब्धाः गोपान् विभज्य तन्वन् सङ्घं बलभद्रकं भवत्कमपि त्वद्बलभीरं दैत्यं त्वद्बलगतमन्वमन्यथा भगवन् कल्पितविजेतृवहने समरे परयुतगं स्वदयिततरं श्रीदामानमधत्ता पराजितो भक्तदासतां प्रतयन् एवं बहुषु विभूमन् बालेषु वहत्सु वाह्यमानेषु रामविजित्तप्रलम्बो जहारतं दूरतो भवद्भीत्या त्वद्दूरं गमयन्तं तं दृष्ट्वा हलिनिविहितगरिमभरे दैत्यस्वरूपमागाद् यत्रूपात् स हि बलोऽपि चकितोऽभूत् उच्चतया दैत्यतनोः त्वन्मुखमालोक्य दूरतो रामः विगतभयो दृढमुष्ट्या वृषदुष्टं सपति पिष्टवानेन हत्वा दानववीरं प्राप्तं बलमालिलिङ्गितप्रेम्णा तावन्मिलतोरिवयोः शिरसि कृता पुष्पवृष्टिरवरघनैः आलम्बो भुवनानां प्रालम्बं निधनमेव मारचयन् कालं विहाय सद्यो लोलम्बरुचे हरे हरे क्लेशान् ॐ श्रीहरये नमः। दशकं 58 त्वयि विहरणलोले बालजालै प्रलम्ब प्रमथनसविलम्बे देनवश्वैरचाराः तृणकुतुकनिविष्टां दूरदूरं चरन्त्यः किमपि विपिनमैषी काक्यमेषां बभूवुः अनधिगतनिताघ क्रौर्यवृन्दावनान्तात् पहिरिदमुपयाताः काननं धेनवस्ताः तव विरहविषण्णा ऊष्मलग्रीष्मताप प्रसरविसरदम्भस्याकुला स्तम्भमापुः तदनु सहसहायैः दूरमन्विष्य शौरे गलितसरणिमुञ्जारण्य सञ्चातखेदं पशुकुलमभिवीक्ष्य क्षिप्रमाणेतुमारात् त्वयि गतवतिः सर्वतो निर्जृम्भे सकलहरितिदीप्ते घोरभाङ्कार भीमे शिखिनि विगतमार्गा अर्धदग्धा इवाताः आहह भुवनबन्धो
पाहि पाहीति सर्वे शरणमुपगता स्वां तापहर्तारमेकम् अलमलमतिभीत्या सर्वतो मीलयध्वं दृशमिति तव वाचा मीलिताशेषु तेषु क्वनु तव दहनोऽसौ कुत्र मुञ्जाडवीसा सपदि ववृतिरेते हन्त भाण्डीर देशे जय जय तव माया केयमीशेति तेषां नुतिभिरुदितहासो भद्रनानाविलासः पुनरपि विपिनान्ते प्राचरपाटलादि प्रसवनिकर मात्र ग्राह्य घर्मानुभावे त्वयि विमुखमिवोचैः तापभारं वहन्तौ तव भजन वदन्तः पङ्कमुच्छोषयन्तौ तव भुजवदुतञ्जत् भूरि तेज प्रवाहौ तपसमयमनैषीः यामुनेषु स्थलेषु तदनु जलदजालैः त्वत्वपुस्तुल्यभाभिः विकसदमलविद्युत्पीतवासो विलासैः सकलभुवनबाजां हर्षदां वर्षवेलां क्षितिधरकुहरेषु स्वैरवासी व्यनैषीः कुहरतलनिविष्टं त्वां गरिष्ठं गिरीन्द्रः शिखिकुलनवकेका काकुभिस्तोत्रकारी स्फुटकुटजकदम्बस्तोम पुष्पाञ्जलिञ्च प्रविदधदनुभेजे देवगोवर्धनोऽसौ अथ शरदमुपेतां तां भवद्भक्तचेतो विमलसलिलपूरां मानयन् काननेषु तृणममलवनान्ते चारु सञ्चारयङ्गाः पवनपुरपते त्वं देहि मे देहसौख्यम् ॐ श्रीहरये नमः दशकम् 59 त्वद्वपुर्नवकलाय कोमलं प्रेमदोहनमशेषमोहनं ब्रह्मतत्त्वपरचिन्मुदात्मकं वीक्ष्य सम्मुहुरन्वहं श्रियः मन्मथोन्मथितमानसाक्रमा त्वद्विलोकन रतास्ततस्ततः गोपिकास्तव न सेहिरे हरे काननोपगतिमप्यहर्मुखे निर्गते भवति दत्तदृष्टयः त्वद्गतेन मनसा मृगेक्षणाः वेणुनादमुपकर्ण्य दूरतः त्वद्विलासकथयाभिरेमिरे काननान्तमितवान् भवानपि स्निग्धपादपदले मनोरमे स्निग्धपादपदले मनोरमे व्यत्ययाकलितपादमास्थितः प्रत्यपूरयत वेणुनालिकाम् मारबाणदुतकेशरीकुलं निर्विकारपशुपक्षिमण्डलं द्रावणं च दृशदामपि प्रभो तावकं व्रजनि वेणुकूजितं वेणुरन्ध्रतरलाङ्गुलीदलं तालसञ्चलितपादपल्लवं तत्स्थितं तव परोक्षमप्यहो संविचिन्त्य मुमुहुर्व्रजाङ्गनाः निर्विशङ्कभवदङ्गदर्शिनीः खेचरी खगमृगान् पशूनपि त्वत्पदप्रणयि काननं च ताः धन्यधन्यमिति नन्वमानयन् आपिबेयमधरामृतं कदा
वेणुभुक्तरसशेषमेकदा दूरतो बत कृतं दुराशयेद्याकुला मुहुरिमा समामुहन् प्रत्यहं च पुनरित्तमङ्गनाः चित्तयोनिजनितादनुग्रहात् बद्धरागविवशास्त्वयि प्रभो नित्यमापुरिह कृत्यमूढताम् रागस्तावज्जायते हि स्वभावात् मोक्षोपायो यत्नतः स्यान्नवा स्यात् तासां त्वेकं तद्वयं लब्धमासीत् भाग्यं पाहि मां मारुतेश भाग्यं पाहि मां वातालयेश ஓம் ஸ்ரீ ஹரையே நமஹ. இன்னைக்கு 54வது தசகத்திலேருந்து 59வது தசகம் வரைக்கும் படிச்சிருக்கேன். ஓம் ஸ்ரீ குருவாயூரப்பா சரணம். ராதே கிருஷ்ணா. ஓம் ஸ்ரீ மகா பெரியவா சரணம். நமஸ்காரம்.